ओङ्कं गणपतये नमः महागणाधिपतये नमः श्रीशिवार्धनारीश्वराष्टकम् अम्भोधरश्यामलकुन्तलायै तटिप्रभाताम्रजटधराय निरीश्वराय निखिलेश्वराय नमः शिवाय च नमः शिवाय प्रदीप्तरत्नोज्ज्वलकुण्डलायै स्फुरन्महापन्नगभूषणाय शिवाप्रियायै च शिवाप्रियाय नमः शिवायै च नमः शिवाय कलितालकाय कपालमालाङ्कितकन्धराय दिव्याम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय कस्तूरिकाकुङ्कुमलेपनायै श्मशानवस्माङ्गविलेपनाय कृतस्मरायै वि नमः शिवाय च नमः शिवाय पादारविन्दार्पितहंसकायै वा पादाब्जराजत्पनि नूपुराय कलामयायै विकलामयाय नमः शिवाय च नमः शिवाय प्रपञ्चसृष्ट्युन्मुखलास्यकायै समस्तसंहारकताण्डवाय समेक्षणायै विषमेक्षणाय नमः शिवाय च नमः शिवाय प्रफुल्लनीलोत्पललोचनाय विकासपङ्केरुवालोचनाय जगज्जनन्य जगदेकत्रेय नम शिवाय नमः शिवाय अतर्बिश्चोध्वद मध्ये पुरा पश्चाच दिदीक्षु दीक्षु सर्व गताय गताय नम शिवाय चम शिवाय उपमनुत मर्दनारीश्वरः वा यह यः पठे शृणुया शिवलोके महीयते इति श्री उपमन्युविरचितं मर्दनारीश्वराष्टकम्